Shri Gurubhyo Namaha, Shri Matre Namaha. Welcome to Vedajanani. Narayaneeyam Dashakam 64. Vrittam Upajati Govinda Pattabhishekam. First, let's see the meanings of this Dashaka, English meanings followed by Tamil meanings. Hey Krishna, after seeing you lifting Mount Govardhana, the cowherds realized you were not an ordinary boy, but the Lord of the universe. They went to Nanda, your father, and asked no more about your horoscope. Nandagopa told them that sage Garga, who predicted about your greatness during your Namakarana. Hearing this, the love and respect the cowherds had for you grew even more than before. Indra, now realizing his mistake and losing his pride, came down to earth. He touched your lotus feet with his jeweled decked crown and praised you sincerely. The divine cow Surabhi performed Abhishekam for you with her milk and gave you the name Govinda. Indra also did Abhishekam to you with the holy water of Ganga brought by his Vahana Airavatam. Because you were now the lord of Gokula, the entire village became filled with such wealth and beauty that even Vaikunta could not match it. One morning, your father Nanda was bathing in the Yamuna river when a servant of the water god Varuna took him away. You immediately went to Varuna's kingdom to bring back your father. Varuna, the god of water, was honored to see you and worshipped you with great respect. You took your father back home, and Nandagopa told everyone about the wonders he had seen. The cowherds now knew you were the Supreme Lord and really wanted to see your divine world. You were kind to them and took them to a special lake. There you showed them a glimpse of your eternal home filled with light, with the greatest sages struggling to sit still. You revealed your divine form so clearly that it was like seeing a fruit in one's own palm. Hey Guruvayurappa, you showed such mercy to your devotees. Please save me also from my sufferings. Dashakam 64. Govind பட்டாபிஷேகம். கிருஷ்ணா, உனது சக்தியை பார்த்த மக்கள் உன்னை பற்றி தெரிந்து கொள்ள நந்தகோபரிடம் உன்னை பற்றி கேட்டார்கள். நந்தகோபரும் தங்களை பற்றிய அனைத்து விவரங்களையும் முனிவர்களின் கணிப்புகளையும் கூறியதும் அவர்கள் உன்மேல் இன்னும் அதிக அன்பு வைத்தார்கள். இந்திரனும் தன் தவறை உணர்ந்து உன்னிடம் மன்னிப்பு கேட்டு உன் காலில் விழுந்து வணங்கினான். காமதேனு பசுவானது பாலாபிஷேகம் செய்து உனக்கு கோவிந்தா என்று பெயர் சூட்டியது. இந்திரனும் உன்னை கங்கை நீரினால் அபிஷேகம் செய்து வழிபட்டான். நீ அரசனானதால் உன்னுடைய ஆயர்பாடி ஸ்வர்க்கத்தை விட அழகாக மாறியது. ஆற்றில் குளித்த உன் தந்தை ஒரு நாள் வருணனின் ஆட்கள் கடத்திச் சென்றனர். நீ அவரை மீட்டுவதற்காக வருணனிடத்திற்கு சென்றாய். உன்னை கண்ட வருணன் உன்னை வணங்கி உன் தந்தையை உன்னிடம் ஒப்படைத்தான். உன் தந்தை உனது பெருமைகளை மக்களிடம் கூறிக்கொண்டிருந்தார். மக்கள் உன்னை முழு முதற் கடவுள் என்று உணர்ந்து உனது உலகத்தை பார்க்க ஆசைப்பட்டனர். அவர்களுக்கு உன் அருமையான வைகுண்ட லோகத்தை காட்சியை ஒரு குளத்தின் வழியாக காட்டினாய். உள்ளங்கையில் நெல்லிக்கனி போல தெளிவாக உன் உலகத்தை அவர்களுக்கு காட்டினாய். கிருஷ்ணா, ஹே குருவாயூரப்பா, என்னையும் காப்பாற்றுவாயாக. Let's chant the Dashaka slowly, each shloka twice. आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वाम् अभिमत्य विश्वे। नन्दं भवज्जातकमन्वपृच्छन्। आलोक्य शैलोद्धरणादिरूपम् प्रभावमुच्चैस्तव गोपलोकाः। विश्वेश्वरं त्वाम् अभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन्। गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः। पूर्वाधिकत्वयि अनुराग येषाम् ऐधिष्ट बहुमानभारः। गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः। पूर्वाधिकत्वयि अनुराग येषाम् ऐधिष्ट बहुमानभारः। ततोऽवमानोदिततत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्य दुष्टावस नष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते। ततोऽवमानोदिततत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्य तुष्टावस नष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते। स्नेहस्नुतैत्वां सुरभिपयोभिः गोविन्दनामाङ्कितम् अभ्यषिञ्चत्। ऐरावतोपाहृद दिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः। स्नेहस्नुतैत्वां सुरभिपयोभिः गोविन्दनामाङ्कितम् अभ्यषिञ्चत्। ऐरावतोपाहृद दिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। जगत्त्रयीशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः। नाकेऽपि वैकुण्ठपतेऽभ्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात्। जगत्त्रयीशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः। नाकेऽपि वैकुण्ठपतेऽभ्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात्। कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुम् अगापुरीं त्वं तां वारुणीं कारणमर्त्यरूपः। कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुम् अगापुरीं त्वं तां वारुणीं कारणमर्त्यरूपः। ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम्। उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्छरितं निचेभ्यः। ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम्। उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्छरितं निजेभ्यः। हरिं विनिश्चित्य भवन्तं एतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमतिदृशस्तान्। हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत्। दुरापमन्यैस्त्वमदीदृशस्तान्। स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते। स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते। The last shloka is Vrittam Malini. करपदरवदेवं देव कुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजाम् तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि माम् अमयेभ्यः। करपदरवदेवं देव कुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि माम् अमयेभ्यः। सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द। श्री हरये नमः। श्री हरये नमः। श्री हरये नमः। Let's chant the Dashakam fully in the medium speed. आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वाम् अभिमत्य विश्वे नन्दं भवज्जातकम् अन्वपृच्छन्। गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः पूर्वाधिकत्वय्यनुराग येषाम् ऐधिष्ट तावद् बहुमानभारः। ततोऽवमानोदित तत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्य तुष्टावस नष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते। स्नेहस्नुतैः सुरभिः पयोभिः गोविन्द नामाङ्कितमभ्यषिञ्चत् ऐरावतोपाहृद दिव्यगङ्गा पातोभिरिन्द्रोऽपि च जातहर्षः। सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द। जगत्त्रयीशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपतेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात्। कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तवानेतुम् अगापुरीं त्वं तां वारुणीं कारणमर्त्यरूपः। ससम्भ्रमं तेन जलाधिपेन प्रभूचितस्त्वं प्रतिगृह्य तातम् उपागतस्तत्क्षणमात्मगेहं पितावत तच्छरितं निजेभ्यः। हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् दुरापमन्यैस्त्वमदीदृशस्तान्। स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्नाः खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते। करपदरवदेवं देव कुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी। त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि माम् आमयेभ्यः। सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। I request you to subscribe to Veda Janani and hit a like and share with your family and friends.